अस्य श्रीनटेशसाहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता। ॐ श्रीशिवाय नमः इति बीजम्, ॐ अनन्तशक्तये नमः इति शक्तिः, ॐ श्रीमहेश्वराय नमः इति कीलकम्। श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः, ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा, ॐ वषट्काराय नमः मध्यमाभ्याम् वषट्, ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम्, ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषट्, ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फट्, ॐ नम्याय नमः हृदयाय नमः, ॐ स्वाहा नमः शिरसे स्वाहा, ॐ वषट्काराय नमः शिखायै वषट्, ॐ हुङ्काराय नमः कवचाय हुम्, ॐ वौषट्काराय नमः नेत्रत्रयाय वौषट्, ॐ फट्कराय नमः अस्त्राय फट्, ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः। ध्यानम् ध्यायेत्कोटिरविप्रभम् तृणयनम् शीतांशुगङ्गाधरम्, दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम्, वह्निण्डोलकराभजम् डमरुकम् वामे शिवाम् श्यामलाम्, कल्हाराम् जपस्रक्षुकाम् कटिकराम् देवीम् सभेशम् भजे। ऊर्ण्याससुडोलवह्निजुगभृद्वामम् कराम्भोरुहम्, धत्ताच्छाक्षस्रकुत्वलाभयकरम् वामम् पदम् कुञ्चितम्, उद्धृत्याधरभूतपृष्ठविलसत् दक्षाङ्घ्रिमर्धाम्बितम्, सामीवस्त्रसुवेणिदृक्कुचभरम् ध्यायेन्नटम् मेळलम्, ध्यायेदात्मविमोहसंस्थितपदम् रक्तांशुकम् शङ्करम्, किञ्चित् कुञ्चितवामपादमतुलम् व्यालम् बबाहुम् त्रिभिः, वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभयम्, पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम्, लम् पृथिव्यात्मने गन्धम् कल्पयामि, हम् आकाशात्मने पुष्पम् कल्पयामि, यम् वायुवात्मने धूपम् कल्पयामि, रम् वह्न्यात्मने दीपम् कल्पयामि, वम् अमृतात्मने अमृतम् कल्पयामि, संसर्वात्मने सर्वोपचाराणि कल्पयामि। ॐ श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः, शिवङ्करः शिवतरः शिष्टहृष्टः शिवागमः, अखण्डानन्दचिद्रूपः परमानन्दताण्डवः, अपस्मृजन्यस्तपादः कृत्तिवासाः कृपाकरः, कालीवादः प्रियः कालः कालातीतः कलाधरः, कालनेता कालहन्ता कालचक्रप्रवर्तकः, कालज्ञः कामदः कान्तः कामारिः कामपालकः, कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः, कालकण्ठः कालकालः कालकूटविशासनः, कृतज्ञः कृतिसारज्ञः कृशानः कृष्णपिङ्गलः, करिचर्माम्बरधरः कपाली कलुषापहः, कपालमालाभरणः कङ्कालः कलिनाशनः, कैलासवासी कामेशः कविः कपटवर्जितः, कमनीयः कलानाथशेखरः कम्बुकन्धरः, कन्दर्पकोटिसदृशः कपर्दी कमलाननः, कराब्जधृतकालाग्निः कदम्बकुसुमारुणः, कमनीय